बद्धानां यत्र नित्यानां मुक्तानामीश्वरस्य च प्रत्यक्षं शेषशेषित्वं सामे सिध्यतु पादुका तव रङ्गधुरीन पादरक्षे विमला मौक्तिकपद्धतिर्विभाति सुहृदि त्वयि साधितापवर्गैः समये संक्रमितेव साधुकृत्या शरणागतः सस्यमालिनीयं तव मुक्तामणिरश्मिनिर्झरौघैः ननु रङ्गधुरीन पादरक्षे जगतिः नित्यमदैव मातृकाभूत् अधिविष्णुपदं परिस्फुरन्ति नवमुक्तामणिनिर्मलप्रकाशा परिपुष्यसि मङ्गलानि पुंसां प्रतिपच्छन्द्रकलेव पादुके त्वम् निहिता नवमौक्तिकापणिस्त्वाम् अभितः काञ्चन पादुके मुरारेः नखचन्द्रमसां पदाश्रितानां प्रतिमा चन्द्रपरम्परेव भाति समतामुपैति वपुषापि सदा भवतीयमूक्तिकमहच्छुरिता हरिपादुके हरिपदोद्भवया कनकापगासुरपुरापगया तव रङ्गचन्द्रतपनीय पादुके विमला समुद्वहति मौक्तिकावलिः चरणारविन्दनखचन्द्रमण्डलप्रणयोपजातनवतारकारुचिम् छन्दचूडमकुटेन लालिता चारुमौक्तिकमयूखपाण्डरा रङ्गनाथपदपद्मसङ्गिनी लक्ष्यसे सुरधुनीव पादुके ये भजन्ति भवतीं तवैव ते मौक्तिकद्युतिविकल्पगङ्गया वर्धयन्तु मधुवैरि पादुके मौलिचन्द्रशकलस्य चन्द्रिकाम् मुक्तामयूकैर्नियतं त्वदीयैः आपूरयिष्यन्नवतं स चन्द्रम् बिभर्ति रङ्गेश्वरपादरक्षे देवो महान्दर्शितसन्नतिस्त्वाम् परिष्कृतामौक्तिकरश्मिजालैः पदस्य गोप्त्री भवती मुरारेः भवत्यनेकोर्मि समाकुलानां पुंसां तमःसागरपोतपात्री रङ्गेशपादप्रतिपन्नभोगां रत्नानुविद्धैर्महितां शिरोभिः मुक्तावदातां मणिपादुके त्वां मूर्तिं भुजङ्गाधिपतेः प्रतीमः मुकुन्दपादावनिमौक्तिकैस्ते ज्योत्स्नामयं विश्वमिदं दिवापि वैमानिकानां न भजन्ति येन व्याकोचतामञ्जलिपद्मकोशाः समाश्रितानामनघां विशुद्धिं त्रासव्यपायं च वितन्वती त्वं सायुज्यमापादयसि स्वकीयैः मुक्ताफलैर्माधवपादुकेन अवैमि पादावनिमौक्तिकानां कीर्णामुदग्रैः किरणप्ररोहैः यात्रोत्सवार्थं विहितां पुरारेः अभङ्कुरामङ्कुरपालिकां त्वां शिवत्वहेतुं सकलस्य जन्तोः श्रोतो विशेषैः सुभगामसङ्ख्यैः मुक्तामयूखैः सुरसिन्धुमन्यां पुष्णासि रङ्गेश्वरपादुके त्वं रङ्गेशयानस्य पदावनि त्वां लावण्यसिन्धोः सविधे निषण्णां परिस्फुरं मौक्तिकजालदृश्यां प्रसूतिभिन्नां प्रतियन्ति शुक्तिम् अवैमि रङ्गेश्वरपादरक्षे मुक्ताफलानि त्वयि निस्तुलानि तेनैव कल्पान्तरतारकाणाम् उक्तानि बीजानि जगद्विधात्रा विक्रम्यमानमभवक्षणमन्तरिक्षम् माया विना भगवता मणिपादरक्षे
व्योमापगा विपुल बुद्बुदर्शनीजैः मुक्तापलैस्तव शुभैः पुनरुक्ततारम् लक्ष्मीविहाररसिकेन पदावलि त्वम् रक्षाविधौ भगवता जगतो नियुक्ता सत्त्वं तदर्हमिग दर्शयसि प्रभूतम् मुक्तामयूखनिकरेण विसृत्वरेण पादार्पणेन भवतीं प्रतिपद्यमाने श्रीरङ्गचन्द्रमसि संभृतमौक्तिकश्रीः अङ्गीकरोषि चरणावनिकान्तिमग्र्याम् उद्विद्यमानकुमुदेव कुमुद्वती त्वम् त्रय्यन्तहर्म्यतलवर्णसुधायितेन ज्योत्स्नाविकल्पितरुचा मणिपादुके त्वम् मुक्तामयीमुरभिदङ्घ्रिसरोजभाजा वर्णेन ते शमयसीव सतामवर्णम् वैकुण्ठपादनखवासनयेव नित्यम् पादावनि प्रसुवते तव मौक्तिकानि आच्छिन्नतापशमनाय समाश्रितानाम् आलोकमण्डलमिषादमृतप्रवाहम् रामानुवृत्तिजटिले भरतस्य मौलौ रङ्गाधिराजपदपङ्कजरक्षिणि त्वम् एकातपत्रितजगत्त्रितया द्वितीयम् मुक्तां शुभिः कृतवती नवमातपत्रम् पादावनिस्फुटमयूकमधुप्रवाहा मुग्धाः परिस्फुरति मौक्तिकपद्धतिस्ते रूढस्य रङ्गपदिपादसरोजमध्ये रेखात्मनः सुरतरोरिव पुष्पपङ्क्तिः आम्रेडितैः पदनखेन्दुरुचामनोज्ञैः मुक्तां शुभिर्मुरभिदो मणिपादुके त्वम् स्वाभाविकीं सकलजन्तुषु सार्वभूमिं प्रायः प्रसक्तिममलां प्रकटीकरोषि निःसीमपङ्कमलिनं हृदयं मदीयं नाथस्य रङ्गवसतेरधिरोढुमिच्छोः मातस्तवैव सहसा मणिपादरक्षे मुक्तां शवस्फटिकसौधतुलां नयन्ती श्यामातनुर्भगवतः प्रतिपन्नतारा त्वं चन्द्रिका विमलमौक्तिकदर्शनीया स्थाने तदेतदुभयं मणिपादरक्षे बोधं क्षणान्नयति बुद्धिकुमुग्भतीं नः उद्घाटपङ्कशमनैर्मणिपादरक्षे मुक्तां शुभिर्मुरविदो नखरश्मिभिन्नैः चूडापदेषु निहिता त्रिदशेश्वराणां तीर्थोदकैः स्नपयसीव पदार्थिनस्तान् रङ्गेशपादनखचन्द्रसुधानुलेपं सम्प्राप्य सिद्धगुलिका इव तावकीनाः संसारसंज्वरजुषां मणिपादरक्षे सञ्जीवनाय जगतां प्रभवन्ति मुक्ताः भावोत्तरैरधिगता भरतप्रधानैः प्रत्युक्तमौक्तिकमिषेन विकीर्णपुष्पा रङ्गेश्वरस्य नियतं त्वजिलास्य भाजः रङ्गस्थलीव ललिता मणिपादुके त्वम् मन्ये मुकुन्दचरणावनिमौळिदेशे पिन्यस्य देवि भवतीं विनतस्य शम्भोः आपादयन्त्यधिकृताः प्रतिपन्नतारम् चूडातुषारकिरणं तव मौक्तिगौघैः पद्मापतेर्विगरतः प्रियमाचरन्ति मुक्तामयूखनिवहैः पुरतो विकीर्णैः कन्दानि काञ्चनपदावनिपद्मिनीनाम् मन्ये विनिक्षिपसि मन्दिरदीर्घिकासु आशास्य नूनमनघां मणिपादरक्षे चन्द्रस्य वारिधिसुता सहजस्य वृद्धिम् धात्रीं मुकुन्दपदयोरणपायिनीं त्वां ज्योत्स्नासमाश्रयति मौक्तिकपङ्क्तिलक्ष्यात् ये नाम केऽपि भवतीं विनयावनम्रैः
उत्तंसयन्ति कृतिनः क्षणमुत्तमाङ्गैः इच्छन्ति रङ्गर्वतेर्मणिपादरक्षे त्वन्मौक्तिकौघनियतामिघते विशुद्धिम् अनुदिनललितानामङ्गुलीपल्लवानाम् जनितमुकुलशोभैर्देवि मुक्तापलैस्त्वम् प्रकटयसि जनानाम् पादुकैरङ्गभर्तुः पदसरसिजरेखा पाञ्चजन्यप्रसूतिम् बलिविमथनवेलाव्यापिनस्तस्य विष्णोः पदसरसिजमाद्वीपावनी देवि नूनम् जननसमयलग्नाम् जाह्नवीतावकानाम् वहति चरणरक्षे वासनाम् मौक्तिकानाम् मधुरिपुपदमित्रैर्वैरविन्दोः सरोजैः शमयितुमिव ताराः सेवमानाश्चिरम् त्वाम् प्रचुरकिरणपूराः पादुके संश्रितानाम् कलिकलुषमशेषम् क्षालयन्तीव मुक्ताः मुकुलितपरितापाम् प्राणिनाम् मौक्तिकैस्वैः अमृतमिव दुहानामाद्रिये पादुके त्वाम् विषधरपनपङ्क्तिर्यत्प्रभावेन मन्ये ललितनटनयोग्यम् रङ्गमासीन्मुरारेः सकृदपि विनतानाम् त्रासमुन्मूलयन्तीम् त्रिभुवनमहनीजाम् त्वामुपाश्रित्य नूनम् न जगति निजकान्तिम् पादुके रङ्गभर्तुः चरणनखमणीनाम् सन्निधौ मौक्तिकानि भुवनमिदमशेषम् बिभ्रतो रङ्गभर्तुः पदकमलमिदम् ते पादुके धारयन्त्याः चिरविहरणखेदात् संभृतानाम् भजन्ति श्रमजलकणिकानाम् सम्पदम् मौक्तिकानि प्रकटितयशसाम् ते पादुके रङ्गभर्तुः द्विगुणितनखचन्द्रज्योतिषाम् मौक्तिकानाम् करणविलयवेलाकातरस्यास्य जन्तोः शमयति परितापम् शाश्वती चन्द्रिकेयम् दिव्यम् धामस्थिरमभियताम् देवि मुक्तामणीनाम् मध्ये कश्चिद्भवति मधुचित्पादुके तावकानाम् न्यस्तो नित्यम् निजगुणगणम् व्यक्तिहेतोर्भवत्याम् आत्मज्योतिषमिततमसाम् योगिनामन्तरात्मा शुद्धे नित्यम् स्थिरपरिणताम् देवि विष्णोः पदे त्वाम् आस्थानीम् ताममितविभवाम् पादुके तर्कयामि आलोकैस्वैर्भुवनमखिलम् दीपवत्व्याप्य कामम् मुक्ताः शुद्धिम् यदुपसदनाद्भिव्रतित्रासहीनाः प्राप्ता शौरेश्चरणकमलम् पादुके भक्तिभाजा प्रत्यादेष्टुम् किमपि वृजिनम् प्रापिता मौढिभागम् देवेन त्वम् दशशतदृशादन्ति राजस्य धत्से मूर्ध्विन्यस्ता मुखपटरुचिम् मौक्तिकानाम् प्रभाभिः तव हरिपादुके पृथुलमौक्तिकरत्नभुवः प्रचलदमर्त्यसिन्दुलहरी सह धर्मचराः पदमजरामरम् विधते कथमम्ब सताम् प्रणतसुरेन्द्रमौळिपलितम् करणाः किरणाः कपर्ते कस्यापि क्षितिधरपदत्रायिणि तथा मुहुर्गङ्गामण्याम् शरति तव मुक्ता मणिमहः मुदारम्भः कुम्भस्थलमनुकलम् सिञ्चति यथा निरालम्बोलम्बोदरकलभशुण्डालचुळकः मुकुन्दपदरक्षिणि प्रणतदीप्तयस्तावकाः क्षरन्त्यमृतनिर्झरम् कमपि मौक्तिकग्रन्थयः मनाकपि मनीषिणो यदनुषङ्गिनस्तत्क्षणात् जरामरणदन्तुरम् जगतिहम् तथापत्रयम् देवश्रीपदलाक्षजातिलकितस्तिष्ठत्युपर्येव ते गौरीपादसरोजयापकधनी मूले समालक्ष्यते
इत्थं जल्पति दुर्मदां मुरभिदः शुद्धान्त चेटी जने प्रायस्त्वं मणिपादुके प्रहसिता मुक्तामयो कच्छलात् रंगेश चरण रक्षा सामे विदधातु शाश्वतीं शुद्धिं यन्मौक्तिक प्रभाभिः श्वेतद्वीपमिव सह्यजाद्वीपम् इति श्रीपादुका सहस्रे मुक्ता पद्धतिरष्टादशी।